ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अच्सन्धिप्रकरणे स्मः। अस्य प्रकरणस्य तत्र दशमः पाठः गतपाठः सम्पन्नः। तस्मिन् पाठे अस्माभिः अचः परस्मिन् पूर्वविधौ इति सूत्रे कश्चन विशिष्टाः व्याख्यागताः विचाराः दृष्टाः। तत्र व्याख्यात्रा उक्तं यत् अचः परस्मिन् इत्यादि सूत्रे स्थानिनि सति यद्भवति तदादेशेऽपि भवति, यद् स्थानिनि सति न भवति तदादेशेऽपि न भवति। अर्थात् तत्र शास्त्रीयस्यापि तत्र कार्याभावस्य अतिदेशः भवति, अशास्त्रीयस्यापि कार्याभावस्य अतिदेशः भवति। तत्र शास्त्रीयस्यापि कार्याभावस्य अतिदेशपक्षे ववुरश्च इत्यादीनि उदाहरणानि पूर्वम् उदाहृतानि एव। तत्र च अशास्त्रीयस्यापि कार्याभावस्य अतिदेशपक्षे तत्र गणयति इत्यादि उदाहरणं सूत्रकारेण तत्र व्याख्यात्रा तत्र प्रतिपादितं। गणयति इत्यत्र अस्माभिः विचारः कृतः यत् गण इत्यत्र गकारोत्तरवर्ती यः अकारः वर्तते तस्य अतोपधायाः इत्यनेन वृद्धिः न भवति। कुतः? यतः परनिमित्तः अजादेशः स्थानिवद् भवति। अत्र परनिमित्तः अजादेशः लोपः अस्माभिः विहितः। स च लोपः स्थानिवत्वं न प्राप्नोति। नैव, सः लोपः स्थानिवत्वं प्राप्नोति। सः लोपः यदा स्थानिवत्वं प्राप्नोति तर्हि सः लोपः अवत् भवति। यतः गण इत्यत्र गणकारोत्तरवर्ती अकारः अपि अस्ति किल, अतः अवत् सः भवति। अवत् यदा भवति तदा उपधाभूतः वर्णः अकारः न लभ्यते। उपधात्वं तदा णकारस्य सम्भवति। अतः तत्र गणयति इति रूपमेव भवति, उपधा वृद्धियुक्तं रूपं गाणयति इति न भवति इति। अत्र उपधा वृद्धेरभावः यः वर्तते सः न शास्त्रीयः। यथा वव्रश्च इत्यत्र न सम्प्रसारणे सम्प्रसारणम् इत्यनेन सम्प्रसारणे परतः सम्प्रसारणस्य निषेधः अथवा अभावः तु शास्त्रीयः आसीत्, परन्तु गणयति इत्यत्र तु तत्र उपधा वृद्धेरभावः यः वर्तते सः शास्त्रीयः नास्ति, नाम केनापि सूत्रेण न विहितः सः अभावः। अतः अशास्त्रीयस्यापि अतिदेशः, अशास्त्रीयस्यापि कार्याभावस्य अतिदेशः अस्य सूत्रस्य प्रसङ्गे भवति अचः परस्मिन् पूर्वविधौ इत्यस्य। अयं विषयः अस्माभिः विस्तारपूर्वकं पूर्वं पठितः। तत्र च अन्ते एकः विषयः उक्तः, यस्य च विषयस्य स्पष्टता अस्माकं न पदान्त इति सूत्रे भविष्यति। स च विषयः न चात्र गकारात् अकारस्य स्थान्यकारान्न पूर्वत्वं णकारेण व्यवधानादिति वाच्यं। पूर्वत्वं ह्यत्र व्यवहित अव्यवहित साधारणम् उत्तरसूत्रे स्वरे निषेधाल्लिङ्गात् तच्च तत्रैव स्पष्टी भविष्यति इत्युक्तम्। नाम अत्र पूर्वत्वं स्थानिवत्सूत्रस्य विषये पूर्वत्वं यद् वर्तते तत्र व्यवहितत्वमपि परिगण्यते, अव्यवहितत्वमपि परिगण्यते। अतः अत्र विद्यमानः यः णवर्णः वर्तते सः तस्य व्यवधानमपि अत्र अङ्गीक्रियते इति। पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये इत्यर्थः। ततः परम् अस्माभिः सूधय उपास्यः इत्यत्र यण् वर्णः यः य इति
तस्य स्थानिवद्भावस्य प्राप्तिः प्रदर्शिता। तत्र मूले उक्तम् इति यणः स्थानिवद्भावे प्राप्ते। नाम स्थानिवद्भावः न जातः वर्तते, परन्तु स्थानिवद्भावस्य प्राप्तिः जाता वर्तते इति उक्तम्। तस्याः स्थानिवद्भावप्राप्तेः निवारणाय अग्रे तत्र सूत्रमारब्धं न पदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चरविधिषु इति। अस्य सूत्रस्य अस्माभिः पदविभागः पदच्छेदः सर्वोऽपि दृष्टः कृतः। तत्र दशविधयः आहत्य परिगणिताः भवन्ति अस्मिन् सूत्रे। येषु दशसु विधिषु तत्र स्थानिवद्भावः न भवति। कीदृशः? परनिमित्तः अजादेशः यः वर्तते तस्य स्थानिवद्भावः न भवति इति वक्तव्यं। परनिमित्तः अजादेशः स्थानिवन्न भवति इति। नाम अचः परस्मिन् पूर्वविधौ इत्यस्य सूत्रस्य कस्मिंश्चित् क्षेत्रेषु निषेधः एतेन क्रियते। साक्षात् तत्र न इत्येव उक्तम्। ततः तत्र अस्य सूत्रस्य अस्माभिः यः अर्थः अस्ति सः अर्थः दृष्टः। पदस्य चरमावयवे द्विर्वचनादौ च कर्तव्ये परनिमित्तः अजादेशः न स्थानिवत् इति सूत्रार्थः दृष्टः। तत्रापि विशिष्य पदान्त इति शब्दग्रहणं यत् सूत्रे कृतं, पदान्तविधौ तत्र स्थानिवद्भावस्य निषेधः यः सूत्रे उक्तः, तत्र आदौ पदान्तशब्देन कीदृशः अर्थः ग्राह्यः इति स्पष्टता आदौ एव क्रियते। तत्र उच्यते, तत्र उक्तं व्याख्यात्रा पदस्य अन्तः अर्थात् चरमावयवः इति। पदान्तस्य विधाने पदान्तकर्मके विधाने अर्थात् पदान्तस्य विधाने अर्थात् को अर्थः? पदान्तकर्मके विधाने पदस्य चर्मावयवे कार्ये। आहत्य अस्य अर्थः कः? नाम पदान्तकर्मके विधाने नाम कोऽर्थः? पदस्य चर्मावयवे कार्ये इति अथवा कर्तव्ये इति। द्विर्वचनादौ च कार्ये, द्विर्वचनादयः तत्र अन्ये ये नवविधयः सन्ति द्विर्वचनसहिताः, तेषु च कर्तव्ये तत्र परनिमित्तः अजादेशः स्थानिवन्न भवति इति अपेक्षितं सूत्रार्थम् आदाय तत्र मूले उक्तवान् पदस्य चरमावयवे द्विर्वचनादौ च कर्तव्ये परनिमित्तः अजादेशः न स्थानिवत् इत्युक्तवान्। तत्र इदानीम् एकैकस्मिन्नपि विधौ परनिमित्तः अजादेशः यः स्थानिवद्भवति तद्विषये चिन्तनं क्रियते। अत्र व्याख्यात्रा अग्रे सूत्रार्थः यः कृतः अस्ति किल, पदस्य चरमावयवे कर्तव्ये इति, नाम पदान्त इति प्रथमविधिसन्दर्भे यः सूत्रार्थः कृतः, पदस्य चरमावयवे कर्तव्ये, यद्यपि अवयवः इति सूत्रे नोक्तं, पदस्य अन्तविषये एव चर्चा कृता वर्तते। क्व? सूत्रे, मूलसूत्रे। तत्र अवयवार्थः कुतः स्वीकृतः, किमर्थः स्वीकृतः, किं तत्र विनिगमकं भवति इत्यादि विषये तत्र अग्रे इदानीं चर्चा क्रियमाणा वर्तते। समीचीनम्। यद्यपि येषु विधिषु स्थानिवद्भावः न भवति,
एतेषां दशानाम् अपि विधीनां क्रमशः एकम् एकम् उदाहरणं वयम् अग्रे पठिष्यामः, विस्तरेण पठिष्यामः। परन्तु सद्यः विचारः कः प्रचलति चेत् पदस्य चरमावयवे कर्तव्ये इति अर्थः किमर्थः कृतः, कुतः कृतः, एवं किल। तत्र कथयति, तत्र अस्माभिः किञ्चित् विचारः कर्तव्यः अस्ति। कश्चन विशिष्टः एव विचारः अग्रे आरभ्यमाणः वर्तते। अतः अहं चिन्तयामि अस्य विचारस्य आरम्भात् पूर्वम् अहम् एकस्मिन् उदाहरणे अस्य सूत्रस्य सङ्गतिं कृत्वा भवतां कृते दर्शयामि, येन अग्रे विषयः भ्रमाय न स्यात्, एवं किल। अस्माभिः प्रकृतया चर्चा आरब्धा वर्तते। यदुदाहरणम् आरब्धं वर्तते तदुदाहरणमादाय एव समन्वयनं कुर्मः। यद्यपि गतपाठे कश्चन समन्वयनप्रकारः तत्र मया लाघवेन उक्तः, परन्तु सूत्रस्य अस्य तथापि प्रयोजनं यद् वर्तते तद् दृढं भवतां बुद्धौ उपविष्टं भवतु। एतदर्थं तद् एकवारं पुनः अस्माभिः अत्र द्रष्टव्यं वर्तते। एवञ्च एतावान् विषयः अस्माभिः गते पाठे, दशमे पाठे विचारितः। अस्मिन् तु एकादशे पाठे वयं सद्यः अस्य सूत्रस्य एकम् उदाहरणं दृष्ट्वा ततः व्याख्यायां प्रवेक्ष्यामः इति बुद्धौ स्थापनीयम्। आम्, क्व स्मः अर्थात् उदाहरणे क्व स्मः इति चेत् सु ध य उपास्यः इत्यत्र अचः परस्मिन् पूर्वविधौ इत्यनेन परनिमित्तः अजादेशः नाम उनिमित्तः अजादेशः स्थानिवत् स्यात् नाम ईवत् स्यात् कदा पूर्ववत्वेन दृष्टः यः वर्तते ततः पूर्वत्वेन कः दृष्टः, धकारः, तस्य विधौ कर्तव्ये। तत्र तस्य कः विधिः कर्तव्यः अथवा अतः कः विधिः कर्तव्यः इति चेत् द्वित्वविधिः कर्तव्यः। एवं तर्हि यदि परनिमित्तः अजादेशः नाम य इति आदेशः स्थानिवत् जातः तर्हि तु द्वित्वं नैव भविष्यति, वा न वा। अतः एव तत्र उच्यते न पदान्तद्विर्वचन इति। पदान्तविधेः उदाहरणम् अग्रे द्रक्ष्यते इति उक्तमेव। वयं सारल्यदृष्ट्या आदौ सूत्रस्य किं कार्यं नाम कीदृशं कार्यम् एतेन सूत्रेण एषु दशसु विधिषु कर्तव्यं वर्तते इति अस्माकीना या चर्चा आरब्धा वर्तते तस्यां चर्चायामेव एतस्य सूत्रस्य सङ्घटनम् एकवारं कुर्मः, एवं किल। किमुक्तम् एतेन द्विर्वचनम् इत्यनेन तत्र किं गृह्यते, द्वित्वम् इति गृह्यते, एवं खलु। अतः एतेन किमुच्यते, परनिमित्तः अजादेशः स्थानिवत् न इति। तर्हि परनिमित्तः अजादेशः कः वर्तते, य इति आदेशः, यश्च उकारं निमित्तीकृत्य एव अत्र उत्पन्नः वर्तते। यदि परतः उ इति अच् एव न स्यात् तर्हि इको यणचि इत्यनेन अस्य स्थाने य इत्येव न स्यात्। कस्य स्थाने, इ इत्यस्य स्थाने। अतः अचः परस्मिन् पूर्वविधौ इत्यनेन यः स्थानिवद्भावः अत्र प्राप्तः आसीत् तस्य स्थानिवद्भावस्य न पदान्तद्विर्वचन इत्यादिना सूत्रेण निषेधः कृतः। समीचीनं। निषेधः यदा कृतः तदा अधुना एषः यवर्णः ईधर्मं न लभते। एष यवर्णः ईधर्मं न लभते इति कृत्वा तत्र अग्रे नाम धकारात् परतः अनच् एव भवति।
नाम अच् न भवति इति। अतः धकारस्य द्वित्वं कर्तुम् अधुना क्लेशः नास्ति। अतः सु ध ध य उपास्यः इति स्थितिः लभ्यते। इतः अग्रिमं कार्यं किं कर्तव्यं तत्तु अग्रे ज्ञास्यते। तर्हि एतत् प्रयोजनम् अस्य सूत्रस्य। समीचीनम्। अयमपि विषयः यद्यपि व्याख्यात्रा अग्रे मूले एव वक्ष्यते, तस्य व्याख्यायाः मूले इत्यर्थः। परन्तु इदानीं वयं पुनः सूत्रार्थानन्तरं यः विचारः अथवा विशिष्टाः ये विचाराः क्रियमाणाः वर्तन्ते व्याख्यायां, तेषां विचाराणां वयं चिन्तनं कुर्मः। तत्र पश्यन्तु, उक्तवान् खलु, अन्तिमा पङ्क्तिः अस्माभिः का पठिता आसीत् गतपाठे, तदेव पदान्तस्य विधाने पदान्तकर्मके विधाने पदस्य चरमावयवे कार्ये द्विर्वचनादौ च कार्ये इति व्याख्यातं क्षन्तव्यः इति यावत् इति एषा पङ्क्तिः पठिता आसीत्। इतः अग्रे अस्माभिः पठनीयमस्ति। किं कथयति पश्यन्तु। तदाह पदस्य चरमेत्यादिना पठितः, सूत्रार्थः अस्माभिः पठितः, समन्वयनमपि कृतम्। अग्रे आगच्छन्तु। अग्रे कथयति पदान्तस्य स्थाने विधौ इति तु न व्याख्यातम्। इतः एव अग्रे कश्चन विचारः आरभ्यते, अवधानेन श्रोतव्यम्। नाम पदान्तस्य स्थाने इति षष्ठी खलु सर्वत्र श्रूयमाणा वर्तते। कुतः? यतः अस्माभिः षष्ठ्यन्ततया अत्र विग्रहः कृतः। एवं खलु, पदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चरां विधयः जश्चरविधयः तेषु जश्चरविधयिषु इति खलु। परन्तु तत्र इदमपि उक्तं यत् कर्मणि षष्ठी वर्तते इत्यपि स्मर्तव्यम्। कर्मणि षष्ठी कथम् इति चेत् कर्तृकर्मणोः कृते एकं सूत्रं कारकप्रकरणे पठिष्यते, तत्र ज्ञास्यते। एवं तर्हि अत्रोक्तं यत् किं कथयति व्याख्याता, पदान्तस्य स्थाने विधौ, नाम पदान्ते यः वर्णः वर्तते तस्य स्थाने विधौ कर्तव्ये, नाम तस्य स्थाने कश्चन विधिः यदा कर्तव्यः भवति तदा परनिमित्तः अजादेशः स्थानिवत् न भवति। एवं रीत्या तु नोक्तम्। एवं खलु, सूत्रार्थः एवम् उक्तः वा न खलु? सूत्रार्थः कथमुक्तः पश्यन्तु। पदस्य चरमावयवे, अपि च एषा चर्चा सद्यः अस्माभिः पदान्त इति यत् प्रथमः विधिः वर्तते तद्विषये अधुना अत्र चर्चा क्रियमाणा वर्तते। एवमेव अग्रेपि तादृशः एव अर्थः गम्यते। द्विर्वचनादौ च कर्तव्ये, अर्थात् द्विर्वचने कर्तव्ये, वरे परतः विधौ कर्तव्ये, यलोपे कर्तव्ये, स्वरे कर्तव्ये इत्यर्थः। अथवा नाम द्विर्वचनादौ च कर्तव्ये, नाम द्विर्वचनसम्बन्धी यः विधिः तद्विधौ कर्तव्ये। एवमेव सूत्रार्थः कृतः। पदान्तस्य स्थाने इति तत्र षष्ठी वर्तते, अतः षष्ठी श्रवणात् तत्र षष्ठीस्थाने योग इति परिभाषाम् आदाय पदान्तस्य स्थाने विधौ कर्तव्ये परनिमित्तः अजादेशः भवति इति तु सूत्रार्थः न कृतः। सूत्रार्थस्तु पदस्य चरमावयवे कर्तव्ये इत्येवं रीत्या एव कृतः। किमर्थम् एवं रीत्या सूत्रार्थः कृतः? तत्र अस्ति रहस्यं। किं रहस्यम् अस्ति? तथा सति, नाम पदस्य चरमावयवे कर्तव्ये इत्येवं सूत्रार्थे कृते सति एषो यन् हसति इत्यसिद्धेः, नाम इति असिद्धेः इति एकः प्रयोगः साधनीयः अस्माभिः। कः सः प्रयोगः?
एषो यन् हसति इति। अयं प्रयोगः विशिष्टः कश्चन प्रयोगः यस्तावत् व्याकरणस्य सैद्धान्तिकं ज्ञानम् आवहति सः एव जानाति यत् अस्य प्रयोगे रहस्यं किम् अस्ति, यथा भवन्तः श्रोतारः ज्ञास्यन्ति अचिरेण। यस्तु सामान्येन तत्र एतत्तदो सुलोपोकोरनै समासे हलि इति सूत्रं पठितवान् भवति, यस्य मनसि एवं भवति सः एषः इति आभ्यां शब्दाभ्यां परतः हल् प्रत्याहारस्थः कश्चन वर्णः यदि भवति तर्हि एषः सः इत्यनयोः सुप्रत्ययस्य लोपः भवति। एष करोति, स करोति, एवं रीत्या तत्र रूपाणि भवन्ति इत्येव सः जानाति। सः तर्हि अत्रापि कदाचित् भ्रान्तः भवति। क्व? एषो यन् हसति इत्यस्मिन् प्रयोगेपि सः भ्रान्तः भवति। भोः, अत्रापि एषः इति शब्दात् परतः हल् अस्ति खलु? यन् इत्यस्य आदौ यकारः अस्ति यः, सः हल् अस्ति एव खलु? अतः अत्रापि एषः इत्यस्य सुप्रत्ययस्य लोपः स्यात् खलु? तथा चेत् कथम् एषः इति प्रयोगः क्रियते? क्षन्तव्यः, कथम् एषो इति उत्वं तत्र क्रियते? एष यन् इति वा वक्तव्यम्, अथवा विवक्षया यत्र सन्धिकार्यं यस्मिन् पक्षे तत्र एषः यन् इति वा वक्तव्यं। नाम विसर्गयुक्तः प्रयोगः विसर्गरहितो वा प्रयोगः स्यात् इति भाति, यदि वयं सामान्येन एतत्तदोः इति सूत्रम् एव पठितवन्तः स्मः। अत्रत्यः सैद्धान्तिकः विचारः अस्माभिः यदि नावगतः भवति। क्वत्यः? न पदान्त इत्यत्रत्यः। तर्हि तत्र विशिष्टा काचित् व्यवस्था अस्माभिः ज्ञातव्या वर्तते। तत्र प्रयोगः अयमेव साधुः वर्तते। कः? एषो यन् हसति इति। अत्रापि मुख्यः विचारः यत्र वर्तते सः भागः वर्तते एषो यन्, तावदेव। तर्हि अपि च एतदपि अवगच्छन्तु, एषो यन् हसति इति एतत् अस्य सूत्रस्य प्रत्युदाहरणं वर्तते। कस्य सूत्रस्य? नपदान्तद्विर्वचन इत्यस्य सूत्रस्य। एवं खलु? उदाहरणं तु अग्रे आगमिष्यति। वयम् एषो यन् हसति इति विचारं समाप्य पदान्तविधौ उदाहरणं किं भवति इति, कानि सन्ति, कौस्तः इत्यादीनि उदाहरणानि द्रक्ष्यामः। तत्र पदान्तविधौ परनिमित्तः अजादेशः स्थानिवद् न भवति इति तत्र उदाहरणं द्रक्ष्यते। इदं तु प्रत्युदाहरणमस्ति। उदाहरणप्रत्युदाहरणयोः तत्र सामान्येन अस्माभिः परिचयः प्राप्तव्यः अस्ति। अर्थात् उदाहरणं तद्भवति यस्मिन् पठ्यमानस्य सूत्रस्य प्रवृत्तिः भवति। नाम पठ्यमानेन सूत्रेण अथवा पठ्यमानस्य सूत्रस्य प्रयोगद्वारा यस्य प्रयोगस्य सिद्धिः भवति अथवा यस्य उदाहरणस्य सिद्धिः भवति तद् उदाहरणम् इत्युच्यते। समीचीनम्। यस्मिन् प्रयोगे सूत्रस्य प्रवृत्तिः न भवति सः प्रयोगः
तस्य सूत्रस्य प्रत्युदाहरणम् इत्युच्यते। ग्रन्थकारस्य शैली अस्ति, अस्य एव ग्रन्थकारस्य नास्ति, एषा प्राचीनपरिपाटी वर्तते। सूत्राणामादौ उदाहरणानि प्रस्तूयन्ते, नाम एषः एतत् सूत्रम् अस्मिन् उदाहरणे कार्यं करोति, एवं रीत्या कार्यं करोति, एतद् अस्य सूत्रस्य उदाहरणम् अस्ति। परन्तु क्वचित् न प्रायशः उदाहरणसमनन्तरं ग्रन्थकाराः तादृशानि अपि उदाहरणानि तत्र यच्छन्ति येषु सूत्रेषु तस्य सूत्रस्य प्रवृत्तिः न भवति। तानि प्रत्युदाहरणानि किमर्थं दीयन्ते? अत्यधिकस्पष्टतार्थं, सूत्रस्य पूर्णतया अस्माकं स्पष्टता भवेत् इति एतदर्थं। नाम अत्र अस्य सूत्रस्य प्रवृत्तिः किमर्थं न जायते इत्येतं विषयं स्पष्टीकर्तुं तत्र प्रत्युदाहरणानि प्रस्तूयन्ते। अत्र वयम् एषो यन् हसति इति यद् उदाहरणं पठिष्यामः तद् वस्तुतः अस्य सूत्रस्य उदाहरणं नास्ति, अस्य सूत्रस्य प्रत्युदाहरणम् अस्ति। कस्य सूत्रस्य? नपदान्त इति सूत्रस्य। कुतः? यतः एषो यन् हसति इति प्रयोगे नपदान्त इत्यस्य सूत्रस्य प्रवृत्तिः एव न भवति इति अहं भवताम् अग्रे गत्वा भ्रमः न स्यात् एतदर्थम् आदौ एव एतं विषयं स्पष्टीकुर्वन्नस्मि। यद्यपि एतं विषयं पश्चात् व्याख्याता अपि कथयिष्यति, परन्तु यदि काचित् कल्पना अस्माकं बुद्धौ यदि भवेत् तर्हि स्पष्टता भवति। अस्माकं यः सिद्धान्तः अस्माभिः विचार्यते अचिरेण एव अधुना, तस्मिन् सिद्धान्ते काचित् स्पष्टता भवति। स्पष्टतया तत्सिद्धान्तगतसोपानानां वयम् अवगमनं कर्तुं शक्नुमः। तर्हि एषः यन् हसति इति उदाहरणे अपि एषः यन् इत्यत्र अस्माभिः विचारः कर्तव्यः अस्ति। तत्रापि अस्य सूत्रस्य प्रवृत्तिः कुतः न भवति इति सर्वम् अग्रे चिन्तनीयं वर्तते। परन्तु तस्य चिन्तनाय एषः यन् इत्यस्य सामान्येन रूपसिद्धिः, एषः यन् इत्यपि नास्ति, एषो यन् इत्यस्य सामान्यरूपसिद्धिः अस्माभिः चिन्तनीया। रूपसिद्धिचिन्तनपूर्वकमेव तत्र अस्माभिः अग्रे गन्तव्यम्। अत्र अहं भवतां कृते आदौ यः विषयः अपेक्षितः तस्य विषयस्य परिचयं दातुम् इच्छामि। अत्र सूत्रद्वयं विशेषेण अपेक्षितम्। यद्यपि अन्यानि अपि बहूनि सूत्राणि अपेक्षितानि, परन्तु प्राधान्येन एतत्तदोः सुलोपो कोरनै समासे हलि इति एकं सूत्रम्, अपि च हसि च इति अपरं सूत्रम्। यदि अपेक्षितं तर्हि अधुनैव भवन्तः एतत् सूत्रद्वयं यत्र कौमुद्यां पठितम् अस्मिन्नेव प्रकरणे एतत् पठितं वर्तते, सन्धिप्रकरणे एव, तर्हि तस्य गत्वा सामान्येन सूत्रार्थं दृष्ट्वा अत्र विचारे प्रवृत्तिं कर्तुम् अर्हन्ति। अथवा मया तु सामान्येन तेषां परिचयः अत्र उच्यते एव। एतत्तदोः इत्यनेन एतद् अपि च तद् इत्यनयोः यः सुप्रत्ययः भवति तस्य सुप्रत्ययस्य लोपः क्रियते। कदा? यदा एतद् तद् अनयोः सुप्रत्ययात् परः कश्चन हल् भवति अथवा किञ्चन व्यञ्जनं भवति तदा। एवं किल? अतः अत्र
उदाहरणं मया उक्तमेव पूर्वम्, अग्रे उदाहरिष्यते। एष शिवः अथवा एष कृष्णः, एष रामः, यत्किमपि अग्रे हल् अपेक्षितः, तावदेव। अतः एष इत्यस्मात् सुप्रत्ययः आगच्छति, तस्य लोपं करोति सः सन्धिविवक्षायां। ततः स शिवः, स रामः, स कृष्णः, अत्रापि तद्वदेव। स इत्यत्र तद् शब्दः भवति, अतः तस्य अत्वादिकं कृत्वा सर्वां प्रक्रियां कृत्वा सुप्रत्ययः यः आयाति तस्य लोपं करोति। ततः अग्रे हल् भवति अतः। समीचीनम्। एतद् सामान्येन तस्य अर्थः दृष्टः, अस्माभिः विचारितः। हसि च, हसि च किं करोति? अस्य सु वर्णस्य, नाम एषः सु, क्षन्तव्यः, सु इति प्रत्ययः, तस्मात् परतः यदि हश् प्रत्याहारस्थः वर्णः भवति, अस्मात् सुप्रत्ययाच्च पूर्वम् अवर्णः भवति, तर्हि अस्य सुप्रत्ययस्य उ इति भवति। यथा देवो हसति अथवा देवो याति। अत्र देव सु याति, याति इत्यत्र य इति वर्णः यः, सः हश् प्रत्याहारे अन्तर्भवति इति कृत्वा सुस्थाने उ भवति, देव उ अनयोः गुणः भवति, देवो याति इति रूपं सिद्ध्यति। एतत् सूत्रमपि अग्रे ससिद्धान्तं पठिष्यते। ये तत्तदो सुलोपपूर्वनञ्समासे हलि इत्येतत् सूत्रमपि अग्रे ससिद्धान्तं पठिष्यते। एवं किल? अस्तु, इदानीं वयं व्याख्यां प्रविशामः। यथा अपेक्षिताः ये विचाराः सन्ति ते अस्माभिः किञ्चित् चर्चिताः। पश्यन्तु किं कथयति। पदान्तस्य स्थाने विधौ इति तु न व्याख्यातं। किं व्याख्यातं मूले? पदस्य चरमावयवे कर्तव्ये परनिमित्तः अजादेशः स्थानिवन्न भवति इति व्याख्यातम्। तथा सति, तथा सति नाम यदि पदान्तस्य स्थाने विधौ कर्तव्ये एवं रीत्या व्याख्यानं यदि क्रियेत, तथा सति एषो यन् हसति इति असिद्धेः, नाम अस्य सिद्धिः न भवति। कुतः? अग्रे कथयति। तथा हि एषः यन् इति छेदः। समीचीनम्। एषः एषो यन् इत्यत्र कथं छेदः? एषः यन्, हसति इति क्रियापदं तु वाक्यस्पष्टतायै योजितं वर्तते। यद्यपि अस्माभिः क्रियमाणे विचारे तस्य सम्बन्धः नास्ति, कस्य? हसति इति क्रियापदस्य सम्बन्धः नास्ति। सामान्येन वाक्यं भवतु, वाक्यं पुरस्कृत्य एषो यन् इत्यनयोः पदयोः अर्थस्पष्टता भवतु, तदर्थं हसति इति एकं क्रियापदं स्वीकृतं। यद्यपि अस्माकं विचारस्तु अत्र एषो यन् इत्यत्र एव अस्ति। एवं खलु? अतः एषः यन् इति छेदः इति कथयति। नाम एवं रीत्या पदच्छेदो भवति, नाम अत्र स्थितिः स्थाप्यते। कथयति अग्रे, यन् इत्यस्य रूपसिद्धिं कथयति। इण् धातोः लटः, नाम इण् गतौ इति कश्चन धातुः वर्तते, तस्य इ इति अवशिष्यते। कः वर्णः? इ। तस्मात् लट् प्रत्ययः क्रियते। केन? वर्तमाने लट् इत्यनेन। तस्य स्थाने शत्रुप्रत्ययः, लटः शतृषा न च वप्रथमा समानाधिकरणे इत्यनेन इणः इ अवशिष्यते, णकारस्य इति संज्ञा भवति। णित्करणस्य तु भिन्नानि प्रयोजनानि पश्चात् ज्ञास्यन्ते। इ
शतृ इत्यस्य प्रत्ययस्य अत् अवशिष्यते. कः अवशिष्यते? अत्. ततः शपि लुकि नाम शप् आगच्छति. विकरणप्रत्ययेन का स्थितिः जायते? इ अ अत्. शपः लुक् भवति. अधिप्रभृतिभ्यः शपः इत्यनेन प्रायः इ अत् इति स्थितौ इ अत् इत्यवस्थायाम् अचिष्णुधातुभ्रुवाङ् योर्यङ् वङ् इत्यनेन इयङादेशः प्राप्तः भवति इ इत्यस्य स्थाने. परन्तु तम् इयङादेशम् अपि प्रबाध्य अत्र यण एव भवतु एतदर्थं तत्र सूत्रम् उच्यते इणो यण् इति. तदेव व्याख्याता अत्र कथयन् अस्ति. इणो यण् इति यण् अर्थात् इण धातुः यः तस्य स्थाने यण भवति. यणः अपि तत्र स्थानसाम्यात् य इति वर्णः एव आगच्छति. कदा? अचिपरतः. एवं किल. तत्र इणो यण इति सूत्रं किं कथयति चेत् इणः अङ्गस्य यणादेशः भवति अचिपरतः. नाम यथा इको यणचि इत्यस्मै सूत्राय अचपरकत्वम् अपेक्षितं तद्वद् अस्मै अपि सूत्राय अच्परकत्वम् अपेक्षितम् एव. अतः यण इत्यत्र नाम इण इ अत् इत्यवस्थायाम् इकारस्य स्थाने यणादेशः भवति. य अत् मेलनेन किं जायते? यत्. यत् इत्यस्मात् सुप्रत्ययः. उदिचां सर्वनामस्थाने धातोः इत्यनेन नुमागमः. अ न त सु हल्ङ्यादिना सोर्लोपः. अ न त संयोगान्तस्य लोपः इत्यनेन तकारस्य संयोगान्तत्वात् लोपः. य न यन् इति अवशिष्यते. यथा पठन् लिखन् गच्छन् क्रीडन् खादन् धावन् इत्यादि तथा. अतः यन् इत्यपि प्रयोगः शत्रन्तः प्रयोगः भवति. समीचीनं. तर्हि एषः यन् इत्यत्र नाम एषो यन् इत्यत्र यन् इति एवमेवं सिद्धः. तत्र अस्माभिः विशिष्टा व्यवस्था दृष्टा यत् यकारः यः लब्धः वर्तते सः ई वर्णस्य स्थाने आदेशत्वात् लब्धः वर्तते. नाम इणो यण इत्यनेन ई स्थाने यण इति आदेशः कृतः. ततः सः य इति आदेशः लब्धः वर्तते. अतः तत्र स्थाने भवति इ, आदेशः भवति य. किञ्च अयं यः वर्तते सः परनिमित्तः अजादेशः वर्तते इति स्मर्तव्यम्. नाम परं निमित्तीकृत्य प्रवृत्तः एषः आदेशः. अतः परनिमित्तः आदेशः एषः वर्तते. यथा परतः शत्रुप्रत्ययस्य यः अकारः यथा शत्रुप्रत्ययस्य शकारस्यापि इति संज्ञा भवति, ऋवर्णस्यापि इति संज्ञा भवति. अतः तम् अकारं निमित्तीकृत्य अयम् आदेशः प्रवृत्तः. यदि सः अकारः एव न स्यात् तर्हि अस्य ई स्थाने य अपि न स्यात्. समीचीनम्. अतः एषो यन् इत्यत्र यन् इत्यस्य रूपसिद्धिः अस्माभिः अत्यावश्यकतया ज्ञातव्या. अन्यथा अत्र कः विचारः अस्ति क्रियमाणः तस्य स्पष्टता न स्यात्.
समीचीनं। तर्हि एषः यन् इति छेदं स्थापितवान् अस्ति कः? व्याख्याता। अस्तु, अग्रे कथयति। अत्र एतत्तदोः इति सुलोपो न भवति इति मया उक्तं खलु। एषः यन् इति या स्थितिः स्थापिता खलु, तत्र विसर्गः नाम कः? सुप्रत्ययः इत्यर्थः। कुतः? यतः तत्र सु इत्यस्य एव रु भवति, रु इत्यस्य एव विसर्गः भवति। अतः वस्तुतः अत्र स्थितिः या स्वीकर्तव्या अस्माभिः, सा स्थितिः वर्तते एष सु यन् इति। समीचीनम्। एष सु यन् इत्यत्र कथयति अग्रे, पश्यन्तु किम्। अत्र एतत्तदोः सुलोपोकोरनै समासे हलि इत्यादि सूत्रं यद् अग्रे पठिष्यते इति, नाम एतेन इत्यनेन सूत्रेण सुलोपः न भवति, एवं खलु। कुतः न भवति कथयति अग्रे। तस्य हलि परतः विधानात् इति, नाम एष सु यन् इत्यवस्थायां सु एतस्मात् परतः यदि हल् अस्ति, तदा एव एतस्य सु इत्यस्य लोपः भवितुम् अर्हति, नान्यथा। समीचीनं। कथयति इह च। इह नाम क्व? एष सु यन् इत्यत्र तस्मिन् कर्तव्ये, तस्मिन् कर्तव्ये नाम सुलोपे कर्तव्ये, सु इत्यस्य लोपः कर्तव्यः वर्तते इति कृत्वा इकारस्थानिकस्य यकारस्य, नाम एष सूयण एष सूयन् इत्यत्र यकारः यः वर्तते, सः यकारः इकारस्थानिकः वर्तते, नाम तस्य स्थानिकः वर्तते, इकारः वर्तते। कथयति इकारस्थानिकस्य यकारस्य स्थानिवद्भावेन अच्त्वात्, नाम परनिमित्तः अजादेशः स्थानिवद्भवति पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये इति कथयति कः? किं सूत्रम् इति चेत् अचः परस्मिन् पूर्वविधौ इति सूत्रम् एवं कथयति। एवं खलु। तर्हि अत्र परनिमित्तः अर्थात् अत् इत्यस्य इत्यत्र विद्यमान अकारनिमित्तः अजादेशः अर्थात् इकारस्य स्थाने य इति आदेशः स्थानिवत् स्यात् अर्थात् ईवत् स्यात्। कदा? पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये। पूर्वत्वेन कः दृष्टः? सु इति दृष्टः। तस्य कस्मिन् विधौ कर्तव्ये? तस्य लोपविधौ कर्तव्ये अथवा तस्य उत्वविधौ कर्तव्ये। यद्यपि उत्वम् अस्माकम् अपेक्षितम् अस्ति, यतः अस्माभिः प्रयोगः कः निर्मातव्यः वर्तते? एषो यन् इति प्रयोगः निर्मातव्यः वर्तते। समीचीनं। तर्हि अत्र सु इत्यस्य अस्माभिः उत्वविधिः कर्तव्यः वर्तते। अतः उत्वविधौ कर्तव्ये एषः परनिमित्तः आदेशः स्थानिवद् भवति। अतः अत्र यकारे इधर्मस्य समारोपद्वारा अथवा अतिदेशद्वारा एतत्तदो सुलोपो कोरनै समासे हलि इत्यस्य सूत्रस्य प्रवृत्तिः नैव भवति। समीचीनम्। एवं वा न वा? कुतः? यतः अग्रे हल् न लभ्यते खलु। यन् इत्यत्र विद्यमानः यवर्णः द्रष्टुमेव हल् इति भासते, परन्तु तस्मिन् इदानीं तस्य स्थानिनः धर्मः प्रविष्टः वर्तते अचः परस्मिन् पूर्वविधौ इति सूत्रेण। अतः सः इदानीम् अच्सम्पन्नः वर्तते। अतः एतत्तदोः इति सूत्रम् इदानीं परतः अचं न पश्यति, क्षन्तव्यः, हलं न पश्यति, अचमेव पश्यति। अतः अत्र सु इत्यस्य लोपः न भवति। क्व? एष सु यन् इत्यत्र। समीचीनम्। अत्र तु उत्वमेव भवति। यद्यपि उत्वपक्षे अपि भवतां मनसि इदानीं शङ्का उत्पन्ना अस्ति, श्रोतॄणां ये ध्यानेन शृण्वन्तः सन्ति। का? भोः,
हल् नास्ति अग्रे इति वदति, पुनः हषि च इत्यनेन उत्वं भवति इत्यपि वदति। हश् किं स्वरेषु अन्तर्भवति वा? हश् अपि हलि एव अन्तर्भवति खलु। अतः यथा एतत्तदो सुलोपो इत्यस्य प्रवृत्तिः अत्र न भवति, तद्वद् हषि च इत्यस्यापि प्रवृत्तिः कथम् इति मनस्सु भवतां जिज्ञासा जाता स्यात्। परन्तु सा जिज्ञासा यदि जाता अस्ति उत्तमा अस्ति, अचिरेण एव तस्याः जिज्ञासायाः अपि निवारणं भविष्यति। वयं च ज्ञास्यामः यत् उत्वे नाम हषि च इति सूत्रेण उत्वे कर्तव्ये यन् इत्यस्य हलादित्वम् एव अस्ति, परन्तु एतत्तदोः इत्यनेन तत्र सुलोपे कर्तव्ये यन् इत्यस्य हलादित्वं नास्ति, अजादित्वम् अस्ति। अतः ताः शङ्काः अधुना यदि उपस्थिताः तासां निवारणं भविष्यति, निश्चयेन भविष्यति, सद्यः प्रकृतमनुसरामः। किं कथयति? पुनः पङ्क्तिं पश्यन्तु। अत्र एतत्तदोः इति सुलोपो न भवति। कुतः? तस्य हलिपरतः विधानात्। इह च तस्मिन् कर्तव्ये नाम तदेव सुलोपे कर्तव्ये अथवा एतत्तदोः इति सूत्रस्य यत् कार्यं तस्मिन् कार्ये कर्तव्ये नाम सुलोपाख्ये कार्ये कर्तव्ये इकारस्थानिकस्य यकारस्य स्थानिवद्भावेन अच्त्वात् नाम तस्य अच्त्वं सम्पद्यते। अतः हल्परकत्वं न लभ्यते। अतः अत्र सुलोपः अपि न भवति एतत्तदोः इत्यादिना। अग्रे उच्यते न च पदान्तेति न च न पदान्तेति निषेधः शङ्क्यः इति। एवं वा न वा? भोः, सूत्रं पठ्यमानमेव अस्ति खलु। किं? न पदान्तो द्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चरविधिषु। एतेन सूत्रेण परनिमित्तः अजादेशः न स्थानिवत् इति स्थानिवद्भावस्य निषेधः उच्यतां खलु। तत्र कथयति न च तथा निषेधः शङ्क्यः। किमर्थं न शङ्क्यः इति चेत् अग्रे पश्यन्तु। यः विधीयमानः पदस्य चरमावयवः सम्पद्यते, एवं खलु, तत्रैव तन्निषेधात्। मूले सूत्रार्थमपि पश्यन्तु, अत्र तस्य सम्बन्धं स्थापयन्तु। सूत्रार्थः कथमुक्तः मूले? पदस्य चरमावयवे कर्तव्ये इति। तस्य अर्थः अयं कः? पश्यन्तु। यः विधीयमानः नाम यः विधिः कर्तव्यः वर्तते तद्विधेः परं पदस्य चरमावयवः सम्पद्यते, तत्रैव तन्निषेधात्। नाम पदान्तविधौ नाम परनिमित्तः नाम पूर्वत्वेन यदा नाम परनिमित्तः अजादेशः यः वर्तते तस्मात् पूर्वत्वेन यदि पदान्तविधिः कश्चन कर्तव्यः वर्तते तर्हि पदान्तविधेः परं तत्र यः विधीयमानः वर्तते, विधिः नाम विधानम् इति उक्तमेव पूर्वं, यः पदान्ते विधीयमानः वर्तते सः तस्य पदस्य चरमावयवः नाम अन्तिमावयवः भवतु, तदा एव अचः परस्मिन् पूर्वविधौ इत्यस्य निषेधः भविष्यति, नान्यथा। अत्रैव सर्वं रहस्यमस्ति, अत्रैव पायिण्ट् अस्ति, अत्रैव अस्माभिः विचार्यमाणस्य बिन्दोः केन्द्रम् अस्ति। अतः एतद् अवधानेन अवगच्छन्तु। तत्रैव निषेधः भवति कस्य? अचः परस्मिन् पूर्वविधौ इत्यस्य। केन? न पदान्त इत्यनेन। तर्हि किम् अत्र तथा अस्ति वा न वा इति परिशीलनीयमस्ति। नाम पदस्य पदान्तविधौ कर्तव्ये एतत्तदोः इत्यनेन यः विधिः करिष्यते तदनन्तरं सः विहितः यः कश्चन वर्तते सः पदस्य चरमावयवरूपः सम्पद्यते वा न वा इति परिशीलनीयम् अस्ति। तत्र कथयति किम्? इह च
विधेयस्य सुलोपस्य पदानवयवत्वात् इति। नाम एष सु हसति क्षन्तव्यः, एष सु यन् इत्यत्र सुलोपः खलु कर्तव्यः इति खलु वदति भवान्। य इत्यत्र स्थानिवद्भावस्य निषेधं विधाय, परन्तु सः सुलोपः तस्य पदस्य अवयवः तु न भवत्येव, अनवयवः भवति सः तु। एवं किल। सुलोपानन्तरं का स्थितिः लप्स्यते? एष यन् इति खलु। एष यन् इति स्थितिः लप्स्यते। परन्तु यदा लोपः एव कृतः सु इत्यस्य, सु इत्यत्र कः नाम कः विधिः क्रियते भवता? लोपविधिः क्रियते। लोपः एव कृतः तर्हि तत्र किम् अवशिष्टं? किमपि न अवशिष्टमेव। भवता विधिः अपि कृतः, तत्र अवशिष्टमपि न किमपि। लोपः तस्य पदस्य अन्त्यः अवयवः अस्ति इति तु वयं कथयितुं न शक्नुमः। किमर्थं कथयितुं न शक्नुमः? यतः सः तु न दृश्यते। तत्र तु पदस्य अन्ते किमपि नास्ति इत्येव उच्यते। लोपः कदापि तस्य पदस्य अन्तावयवः भवितुं नार्हति। एवं किल। अतः एव तत्र सूत्रार्थकरणसमये किमुक्तं? पदस्य चरमावयवे कर्तव्ये। नाम पदान्त इत्यनेन किं ग्राह्यं? यदा परनिमित्तः अजादेशः यः भवति तस्य स्थानिवद्भावनिषेधः तदैव, यदि ततः पूर्वत्वेन दृष्टस्य यदा विधिः क्रियते तदा विधेः करणानन्तरं सः यद्विधानं क्रियते तद् विहितं यत्किमपि तत् तस्य पदस्य अन्तावयवः स्यात्, अन्तिमावयवः स्यात्, चरमावयवः स्यात्। एतत्तदोः इत्यनेन कृतः सुलोपस्तु तस्य अन्तिमावयवः सुतरां भवितुं नार्हति। लोपः कृतश्चेत् कस्यचित् तत्र अस्तित्वमेव नास्ति, तर्हि अवयवत्वमपि कथम्? अतः अत्र परनिमित्तः अजादेशः यः भवति सः स्थानिवदेव भवति। नाम य इति यः वर्तते, यन् इत्यत्र यः य इति वर्णः वर्तते, सः स्थानिवद्भावं प्राप्नोत्येव। कुतः? यतः ततः पूर्वं यः लोपविधिः कर्तव्यः तत्कर्तव्ये चरमावयवत्वेन किमपि न लप्स्यते। यदि तु चरमावयवत्वेन कश्चन अत्र लभ्यते स्म तर्हि तु अत्र स्थानिवद्भावस्य निषेधः न पदान्त इत्यनेन कर्तुं शक्यते स्म। परन्तु तथा नात्र किमपि दृश्यमानं वर्तते। अत एव तत्र एतादृशः सूत्रार्थः क्रियते। किं? पदस्य चरमावयवे कर्तव्ये। कुतः? इष्टः प्रयोगः अपेक्षितः अस्ति। एषः, एषो यन् हसति इत्यादि। एवं खलु। तर्हि तत्र इदमपि कथयन्नस्ति अग्रे। किं? यदि पदान्तस्य स्थाने इति सूत्रार्थः क्रियेत तर्हि किं स्यात्? एवं खलु। यतः अस्माभिः विचारः एव इतः एव आरब्धः। कुतः? नाम पदस्य तत्र पदान्तस्य स्थाने एवं तु सूत्रार्थः न कृतः, परन्तु सूत्रार्थः कथं कृतः? पदस्य चरमावयवे कर्तव्ये एवं सूत्रार्थः कृतः। तर्हि अग्रे कथयति, पदान्तस्य स्थाने विधौ इति व्याख्याने तु, नाम पदान्तस्य स्थाने विधौ इति व्याख्यानं यदि क्रियेत तर्हि तु इह यकारस्य स्थानिवद्भावः न सिद्ध्येत्। एवं खलु। तर्हि पदान्तस्य स्थाने विधिः नाम सुलोपविधिरपि पदान्तस्य स्थाने विहितः एव कश्चन विधिः भविष्यति। एवं खलु। यतः सुप्रत्ययसहितः एष सु इति एतावान् समुदायः पदान्तत्वं भजते। अतः अस्य पदान्तस्य अन्ते सु इत्यस्य लोपविधिः भवति स्म।
अतः लोपविधौ कर्तव्ये अत्र स्थानिवद्भावस्य निषेधः भवति स्म। स्थानिवद्भावस्य निषेधः यदि भवति स्म तर्हि तु एतत्तदोः इत्यस्य प्रवृत्त्यर्थं क्लेशः एव न भवति स्म। तर्हि एष यन् इति अनिष्टः प्रयोगः लभ्यते स्म। अतः एव पदान्तस्य स्थाने इति सूत्रार्थः नोच्यते। यतः तदा तु यकारस्य स्थानिवद्भावः न सिद्ध्यति स्म, स च अपेक्षितः। एवं किल? कथयति लोपस्य पदान्तसकारस्य स्थाने विधानात्, नाम लोपः यः वर्तते सः पदान्ते विद्यमानः यः सकारः वर्तते तस्य सकारस्य स्थाने विधीयते इत्येतदर्थम्। समीचीनम्। अग्रे कथयति। तर्हि इदानीं सा एव जिज्ञासा या अस्माकं बुद्धौ मध्ये उत्पन्ना, मया च किञ्चित् आरब्धा आसीत्। तर्हि हसि च इत्यनेन भोः उत्वमपि कथं वा न वा? तत्र कथयन्नस्ति। किं कथयति? अत्र हसि च इत्युत्वे तु कर्तव्यः यकारः न स्थानिवद् भवति इति। एवं खलु? नाम हसि च इत्यनेन यदि उत्वं कर्तव्यं भवति तर्हि यन् इत्यस्य यः यकारः वर्तते सः स्थानिवद्भावं न प्राप्नोति। नाम तत्र तु नपदान्तद्विर्वचन इत्यादि निषेधः प्रवर्तते एव। कुतः तत् कथयति? उकारस्य, नाम सुस्थाने उ खलु विधातव्यः केन? हसि च इत्यनेन। उकारस्य विधीयमानस्य पदचरमावयवत्वात् इति। नाम हसि च इत्यनेन सु इत्यस्य स्थाने यः उवर्णः विधास्यते सः उवर्णः तत्रैव स्थास्यति सः उवर्णः। ततः लोपवत् तस्य अदर्शनं न भविष्यति। एवं किल? तत् एष इत्यस्य, एषो इत्यस्य अन्तावयवत्वेन भूत्वा स्थास्यति। कः? सः उकारः। एवं वा न वा? अतः तथा चेत् कृतः सूत्रार्थः तत्र सङ्गच्छते। कथं कृतः? पदस्य चरमावयवे कर्तव्ये। नाम इदानीं सुस्थाने उ इति यदि क्रियते तर्हि सः उ तस्य चरमावयवत्वेन, नाम अन्तिमावयवत्वेन तत्र स्थास्यति। लोपवत् ततः नापगमिष्यति। एवं खलु? अतः एतादृशस्थितौ तत्र लब्धायां परनिमित्तः अजादेशः स्थानेवत् न भवति इत्येव। अर्थात् अचः परस्मिन् पूर्वविधौ इत्यस्य निषेधः अत्र भवत्येव। अत्र नाम क्व? एषो यन् इत्यत्र, नाम हसि च इत्यस्य प्रवृत्तिसमये तु परनिमित्तः अजादेशः स्थानिवद्भावमादाय प्रवर्तते एव इत्यर्थः। समीचीनं। नाम क्षन्तव्यः, स्थानिवद्भावस्य निषेधः प्रवर्तते एव इत्यर्थः। स्थानिवद्भावस्य निषेधः यदि प्रवृत्तः तर्हि अयं यन् इत्यस्य यः यवर्णः सः यवर्णः स्थानिवत् न भवति, अर्थात् ईवत् न भवति। ईवत् न भवति इति कृत्वा तत्र सः य हल् एव तिष्ठति, अर्थात् हश् प्रत्याहारे एव तस्य परिगणनं भवति। हश् प्रत्याहारे एव यदि परिगणनं भवति तर्हि उत्वम् अपि निर्बाधम्। अतः एष उ गुणः एषो यन् हसति इति प्रयोगः अपि सिद्धः भवति। समीचीनम्। इति एतावान् विशेषः अत्र अस्माभिः कश्चन दृष्टः सूत्रार्थकरणे। अयञ्च सूत्रार्थः यः कृतः सः बुद्ध्या परिकल्प्य न कृतः वर्तते। तत्र
भाष्यस्य स्वारस्यमेव इत्थं वर्तते, तच्च वयं भाष्यगतस्वारस्यम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठे तावत् एतावानेव विचारः भवतु। अत्रैव मङ्गलं कुर्मः। कृतान् विचारान् सम्यक्तया भवन्तः चिन्तयन्ति चेत् अग्रे इतोपि स्पष्टता भविष्यति। मङ्गलं। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च 11 पाठः अच्सन्धिप्रकरणस्य समाप्तिं गतः। नमः सर्वेभ्यः श्रोतृभ्यः।